चतुर्थस्कन्धः अथ चतुर्दशोऽध्यायः 14th chapter from sloka 14. मुनय ऊचुः कृपवर्य निबोधैतत् यत्ते विज्ञापयाम भोः आयुष्रीबलकीर्तीनाम् तवतातनि विवर्धनम् धर्म आचरितः पुंसा वाङ्मनःकाय बुद्धिभिः लोकान् विशोकान् वितरति अतानन्त्यमसङ्गिना सते मा विनशेद्वीर प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति यस्मिन् विनष्टे नृपतिः विसर्गम् राजन् असाध्वमात्येभ्यः चोरादिभ्यः प्रजा नृपः रक्षन् यथा बलिं गृह्णन् इह प्रेत्य च मोदते यस्य राष्ट्रे पुरीं चैव तदयान् यज्ञपूरुषः युज्यते स्वेन धर्मेण जने
कस्य राज्यो महाभाग भगवान् भूतभावनः परितुष्यति विश्वात्मा तिष्ठतो निज शासने तस्मिन् तुष्टे किमप्राप्यम् जगताम् ईश्वरेश्वरे लोकासपालाये तस्मै हरन्ति बलिमादृताः हम सर्वलोकामर यज्ञसङ्ग्रहम् त्रयीमयं द्रव्यमयं तपोमयं यज्ञैर्विचित्रै यजतो भवायते राजन् स्वदेशान् अनुरोधुमर्हसि यज्ञेन युष्मद्विषये द्विजातिभिः गायमानेन सुराकलाहरेः तिष्ठासु तिष्ठा प्रदिशन्ति वाञ्छितम् तद्हेलनं नार्हसि वीरचेष्टितुम् तेन उवाच बालिशाबतयूयं वा अधर्मे धर्ममानिनः ये वृत्तिदं पतिं हित्वा जारं पतिमुपासते अवजानन्त्यमी मूढा
रूपरूपिणमीश्वरम् नानुविन्दन्ति ते भद्रम् इह लोके परत्र च को यज्ञपुरुषो नाम यद्रवो भक्तिरीदृशी भर्तृस्नेहविदूराणाम् यथाचारे कुयोषिता कृष्णोर्विरिञ्चो गिरिश इन्द्रो वायुर्यमो रविः पर्जन्यो धनजः सोमः क्षितिरग्निरपाम्पतिः एते चान्ये च विबुधाः प्रबहवो वरशापयोः गृहे भवन्ति नृपतेः सर्वदेवमयो नृपः तस्मान्मां कर्णभिर्विप्रा यजध्वं गतमत्सराः बलिं च मह्यं हरत मत्तोऽन्यत् कोऽग्रभुः पुमान् मैत्रेय उवाच इत्थं विपर्ययमतिः पापीयानुपथं गतः अनुनीयमानस्तद्याज्ञाम् न चक्रे भ्रष्टमङ्गलः इति ते सत्कृतास्तेन
विद्या पंडितमानिना भग्नाया भव्ययज्ञायाम् भव्ययज्ञायाम् तस्मै विदुरचुक्रुदुः अन्यथा मन्यतामेष पापप्रकृतिदारुणः जीवन् जगदसावासु कुरुते भस्मसाध्रुवम् नायमर्हत्य सद्वृत्तः नरदेव वरासनम् योधि यज्ञपतिं विष्णुम् विनिन्दत्यनपत्रपः विनिन्दति अधपत्रपः को वैनं परिचक्षीत येनमेकभृते शुभम् प्राप्त ईदृशमैश्वर्यम् यद् अनुग्रहभाजनः इत्थं व्यवसिता हन्तुम् विषयोरूढमन्यवः निजग्दुर्हुङ्कृतैर्वेणम् हतमच्युतनिन्दया ऋषिभिस्वाश्रमपदम् गते पुत्रकलेवरम् सुनीता पालयामास विद्या योगेन शोचति
एकदा मुनयस्ते तु सरस्वत्सलिलाप्लुताः वाग्मीं सत्कथा चक्रुः उपविष्टा सरित्तटे ईक्ष्योति तान् तदुत्पातान् आहुर्लोकभयङ्करान् अप्यभद्रम् अनाथाय तस्युभ्यो न भवेद्भुवः एवं मृषन्त ऋषयः भावतान् सर्वतो दिशम् कांसुः समित्थितो भूरिः चोराणाम् अभिलुम्पताम् तदुपद्रवमाज्ञाय लोकस्य वसुलुम्पताम् भर्तरि उपरते तस्मिन् अन्योन्यं च जिघांसताम् तदुपद्रवमाज्ञाय लोकस्य वसुलुम्पताम् भर्तरि उपरते तस्मिन् अन्योन्यं च जिघांसताम् चोरप्रायं जनपदम् हीनसत्त्वमराजकम् लोकानावारयच्छक्त्याम् अपि तद्धोषदर्शिनः सरप्रायं जनपदम् हीनसत्त्वमराजकम् लोकान्नवारयन् शक्ता अपि तद्धोषदर्शिनः ब्राह्मणसमदृक्षान्तः दीनानां समुपेक्षकः शवते ब्रह्मचर्यापि भिन्नभाण्डात्मयो यथा दीनानां समुपेक्षकः श्रवते ब्रह्मणस्यापि
नागस्य वंशो राजर्षेः नागस्य वंशो राजर्षेः नागस्य वंशो राजर्षेः एष संस्थातुमर्हति अमोघवीर्या हि नृपाम् वंशेऽस्मिन् केशवाश्रयाः संस्थातुमर्हति अमोघवीर्या हि नृपाम् वंशेऽस्मिन् केशवाश्रयाः विनिश्चित्यैवं ऋषयः विपन्नस्य महीपतेः अमन्तुरूरुन्दरसाम् तत्रासीद्बाहुको नरः काककृष्णोति ह्रस्वाङ्गः स्वबाहुर्महाहनुः स्वपानिम्ननासग्रहान् रक्ताक्षस्ताम्रमूर्धजः संस्तुते वनतं दीनम् किं करोमीति वादिनम् ऋषीदेत्यब्रुवन्तात सनिषादस्ततो भवत् अस्य वंश्यास्तु निषाद गिरिकानन गोचराः देहाहरज्जायमानः येन कल्मम् उल्बणम् येन कल्मषम् उल्बणम् गिरिकानन गोचराः